सर्वेभ्यः नमो नमः सुस्साय च। अद्य प्राचीननव्यन्यायशास्त्रपरिचयं कुर्मः। भारतीयदर्शनानि द्विधा विभज्यते, आस्तिकदर्शनानि नास्तिकदर्शनानि चेति। तत्र आस्तिकदर्शनेषु साङ्ख्यदर्शनं, योगदर्शनं, न्यायदर्शनं, वैशेषिकदर्शनं, पूर्वमीमांसादर्शनम्, उत्तरमीमांसादर्शनम् उत वेदान्तदर्शनं च अन्तर्भवन्ति। नास्तिकदर्शनेषु चार्वाकदर्शनं, जैनदर्शनं, बौद्धदर्शनं च अन्तर्भवति। तत्र न्यायदर्शनस्य अपरनामानि सन्ति आन्वीक्षिकी, न्यायविस्तरः, न्यायदर्शनं, न्यायविद्या, गौतमीविद्या, हेतुविद्या, हेतुशास्त्रं, प्रमाणशास्त्रं, तर्कशास्त्रं, तर्कविद्या, वादविद्या, अक्षपाददर्शनं चेति। यतोहि गौतममुनेः अपरनाम वर्तते अक्षपादः इति। न्यायस्य लक्षणानि सन्ति। नीयते अनेन इति न्यायः। प्रमाणैः अर्थपरीक्षणं न्यायः। पञ्चावयववाक्यं न्यायः इति। तत्र न्यायदर्शनस्य उपज्ञाता वर्तते गौतममुनिः। गौतमः स्वेन तर्केण खण्डयन् तत्र हि अथ भगवता अक्षपादेन निःश्रेयसहेतौ शास्त्रे प्रणीते इति न्यायवार्तिकतात्पर्यटीकायां द्रष्टुं शक्नुमः। पद्मपुराणस्य उत्तरखण्डे 63-200 अध्याये एवमुच्यते। कणादेन तु सम्प्रोक्तं शास्त्रं वैशेषिकं महत्, गौतमेन तथा न्यायं साङ्ख्यं तु कपिलेन वै इति। न्यायभाष्ये एवमुक्तमस्ति। योक्षपादं ऋषिं न्यायः प्रत्यभात्वदतां वरम्, तस्य वात्स्यायनेनेदं भाष्यजातमवर्तयत् इति। न्यायवार्तिके एवमुच्यते। यदक्षपादप्रवरो मुनीनां क्षमाय शास्त्रं जगतो जगात, कुतार्किकज्ञाननिवृत्तिहेतु करिष्यते तत्र मया निबन्धः इति। तत्र न्यायमञ्जर्यां प्रथमाध्याये इत्थमुच्यते। अक्षपादप्रणीतो हि विततो न्यायपादपः, सान्द्रामृतरसस्यन्द फलसन्दर्भनिर्भरः इति च। तत्र गौतमः द्विधा भवति इति अपि उच्यते। गौतमीविद्या मेधातिथि गौतमः, गौतमेन कृता इति। तत्र प्रमाणं, प्रमेयं, वादः चेति विषयाः सन्ति। अक्षपाददर्शनम् अक्षपादगौतमेन कृतं। तत्र अवयवः, अन्यमतपरीक्षा, प्रमाणविशदीकरणं च वर्तते। न्यायशास्त्रस्य प्रामाणिकग्रन्थाः सन्ति। न्यायसूत्रं, न्यायदर्शनं, पञ्चाध्याय न्यायसूत्रं
तत्र प्रामाणिकग्रन्थः न्यायसूत्रं वर्तते। न्यायसूत्रे 5 अध्यायाः सन्ति। प्रत्यध्यायं 2 आह्निके स्तः। अर्थात् आहत्य 10 आह्निकाः सन्ति न्यायसूत्रे। शास्त्रप्रवृत्तिः तत्र तर्कसङ्ग्रहानुसारेण उद्देशः नाम नाम्ना वस्तुसङ्कीर्तनम् उद्देशः। न्यायभाष्यानुसारेण नामधेयेन पदार्थमात्रस्य अभिधानम् उद्देशः। लक्षणं किम् इति तर्कसङ्ग्रहकारः वदति। असाधारणधर्मकथनं लक्षणम्। न्यायभाष्यानुसारेण उद्दिष्टस्य तत्त्वव्यवच्छेदको धर्मो लक्षणम् इति न्यायभाष्ये। उद्देशः लक्षणं परीक्षा। तर्कसङ्ग्रह मतानुसारेण लक्षितस्य लक्षणं सम्भवति न वा इति विचारः परीक्षा भवति। न्यायभाष्यानुसारेण लक्षितस्य यथालक्षणम् उपपद्यते न वा इति प्रमाणैः अवधारणं परीक्षा इति। तत्र प्रतिपाद्यविषयाः कुत्र? न्यायसूत्रे प्रतिपाद्यविषयः 16 पदार्थाः सन्ति। 16 पदार्थाः नाम प्रमाणं, प्रमेयं, संशयः, प्रयोजनं, दृष्टान्तः, सिद्धान्तः, अवयवः, तर्कः, निर्णयः, वादः, जल्पः, वितण्डा, हेत्वाभासः, छलं, जातिः, निग्रहस्थानम् चेति 16 पदार्थाः सन्ति। शास्त्रोद्देशः न्यायशास्त्रस्य उद्देशः कः? निःश्रेयसप्राप्तिः अथवा अपवर्गप्राप्तिः भवति। न्यायसूत्रग्रन्थस्य प्रथमं सूत्रमेव एतदेव। किं? प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयवादजल्पवितण्डा हेत्वाभासच्छलजातिनिग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। तत्र न्यायसूत्रे द्वितीयसूत्रं भवति दुःखजन्मप्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः इति। तत्र न्यायसूत्रस्य प्रथमाध्याये प्रथमान्युके 22तम सूत्रं भवति। तदत्यन्तविमोक्षो अपवर्गः इति। दुःखस्य आत्यन्तिकी निवृत्तिः अपवर्गः। पदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः भवति। न्यायदर्शनानुसारेण 16 पदार्थाः सन्ति। वैशेषिक तत्रापि नव्यन्यायदर्शनानुसारेण 7 पदार्थाः सन्ति। अत्र न्यायदर्शनं प्रमाणप्रधानं भवति।
तत्र संवादप्रकाराः नियमाः साङ्केतिकविज्ञानं चेति पञ्चावयववाक्यं न्यायः भवति। तत्र सम्पूर्णन्यायशास्त्रस्य विषयाः मुख्यविषयाः सन्ति। आदौ प्रमाण न्यायशास्त्रे 4 प्रमाणानि न्यायशास्त्रम् अङ्गीकुर्वन्ति। प्रत्यक्षम् अनुमानम् उपमानं शब्दः चेति। तत्र 12 प्रमेयानि सन्ति। आत्मा शरीरम् इन्द्रियम् अर्थः बुद्धिः मनः प्रवृत्तिः दोषः प्रेत्यभावः अर्थात् मरणानन्तरं पुनर्जन्मः भवति। पुनर्जन्मः नास्ति चेत् प्रेतरूपेण गच्छति खलु तदेव। फलं दुःखम् अपवर्गः चेति। आत्मा शरीरम् इन्द्रियम् अर्थः बुद्धिः मनः प्रवृत्तिः दोषः प्रेत्यभावः फलं दुःखम् अपवर्गः चेति 12 प्रमेयानि। वाद तत्र बहु भवति। वादजल्पवितण्डाः कथा अस्ति। संशयादयः पदार्थाः वादमार्गाः सन्ति। अवयवः 5 अवयवाः सन्ति। प्रतिज्ञा हेतुः उदाहरणम् उपनयः निगमनं चेति। अन्यमतपरीक्षा क्षणिकविज्ञानवादः शून्यतावादः बुद्धिनित्यतावादः ब्रह्मपरिणामवादः च अत्र न्यायशास्त्रे अन्तर्भवन्ति। न्यायशास्त्रस्य पञ्चग्रन्थी भवति। गौतममुनेः न्यायसूत्रं, पुनः न्यायसूत्रस्य व्याख्यानरूपेण वात्स्यायनस्य न्यायभाष्यम्, उद्योतकरस्य न्यायवार्तिकं, वाचस्पतिमिश्रस्य न्यायवार्तिकतात्पर्यटीका, उदयनाचार्यस्य न्यायवार्तिकतात्पर्यटीकापरिशुद्धिः इति ग्रन्थस्य नाम वर्तते। एवं न्यायशास्त्रे मुख्यतया 4 प्रकरणग्रन्थाः सन्ति। तत्र मुख्यः भवति प्रमाणस्य प्राधान्यस्य अनुसारेण भासर्वज्ञस्य न्यायसारः। अत्र 3 प्रमाणानि एव वर्तन्ते। न्यायसारस्य व्याख्यानं भवति न्यायभूषणम्। अस्य कर्ता भवति मलधारिराजशेखरः इति। न्यायग्रन्थाः वैशेषिकपदार्थानामपि विचार्यन्ते। तत्र वैशेषिकपदार्थानां विषये यद् नव्यन्यायरीत्या आगतः तत्र प्रथमः अस्ति वरदराजस्य तार्किकरक्षा। ग्रन्थेऽस्मिन् 3 अध्यायाः आसन्। एवं 14 पुनः 7 पदार्थान् प्रमेये अन्तर्भावयति।
अत्र केशवमिश्रस्य तर्कभाषा षट्पदार्थान् प्रमेयेषु अर्थे अन्तर्भावयति। केशवमिश्रस्य तर्कभाषा इति ग्रन्थः। पुनः वैशेषिकग्रन्थाः प्रमाणविषये न्यायरीत्या विचारः यत्र क्रियते चेत् ते ग्रन्थाः भवन्ति। श्रीवल्लभाचार्यस्य न्यायलीलावती। अत्र षट्पदार्थाः एव सन्ति। गुणे बुद्धौ न्यायप्रमाणानि चर्चितानि। पुनः वैशेषिकग्रन्थः भवति अन्नभट्टस्य तर्कसङ्ग्रहः, विश्वनाथन्यायपञ्चाननस्य भाषापरिच्छेदः उत कारिकावली उत न्यायसिद्धान्तमुक्तावली नाम ग्रन्थः। पुनः लौगाक्षिभास्करस्य तर्ककौमुदी नाम ग्रन्थः। न्यायपदार्थ एवं वैशेषिकपदार्थश्च। तत्र शशधरस्य न्यायसिद्धान्तदीपः नाम ग्रन्थे न्यायपदार्थाः वैशेषिकपदार्थाः च प्रतिपादे। वैशेषिकपदार्थानां प्रतिपादनं वर्तते। पुनः तत्त्वचिन्तामणिः नाम एकः ग्रन्थः। अस्य प्रमाणचिन्तामणिः इत्यपि नामान्तरं वर्तते। गङ्गेशोपाध्यायः एव कर्ता भवति ग्रन्थस्य। तत्त्वचिन्तामणि ग्रन्थे 4 खण्डाः वर्तन्ते। प्रत्यक्षखण्डः, अनुमानखण्डः, उपमानखण्डः, शब्दखण्डश्च। अत्र प्रामाण्यवादः भवति। तत्त्वचिन्तामणेः व्याख्यानानि सन्ति। वर्धमान उपाध्यायस्य तत्त्वचिन्तामणिप्रकाशः, पक्षधरमिश्रस्य उत जयदेवस्य तत्त्वचिन्तामण्यालोकः, श्रीशङ्करमिश्रस्य उत उपस्कारस्य तत्त्वचिन्तामणिमयूखः, वासुदेवमिश्रस्य तत्त्वचिन्तामणिटीका, रुचिदत्तमिश्रस्य तत्त्वचिन्तामणिप्रकाशः, रघुनाथशिरोमणेः तत्त्वचिन्तामणिदीधितिः, मधुरानाथतर्कवागीशस्य तत्त्वचिन्तामणिरहस्यं, जगदीशतर्कालङ्कारस्य तत्त्वचिन्तामणिदीधितिप्राशिका चेति व्याख्यानानि सन्ति। पुनः गदाधरभट्टाचार्यस्य गदाधरी नाम ग्रन्थः। चिन्तामणिदीधितिप्रकाशिका, तत्त्वचिन्तामणि व्याख्या, तत्त्वचिन्तामण्यालोकटीका, मुक्तावलीटीका, रत्नकोशवादरहस्यं चेति ग्रन्थाः भवन्ति। तत्र वादग्रन्थाः सन्ति। कस्य? गदाधरभट्टाचार्यस्य बहवः वादग्रन्थाः सन्ति। तेषु केचन भवन्ति आख्यातवादः, शक्तिवादः, कारकवादः, स्मृतिसंस्कारवादः, नञ्वादः, शब्दप्रामाण्यवादप्रामाण्यवाददीधितिटीका, रहस्यं, बुद्धिवादः,
मुक्तिवादः विधिवादः विषयतावादः व्युत्पत्तिवादश्चेति वादग्रन्थाः सन्ति। प्राचीननवीननैयायिकानां कालः अपि पश्यामः। तत्र प्राचीनतमः भवति 2शताब्द्यां जन्म प्राप्तवान् गौतमः। पुनः 4शताब्द्यां वात्स्यायनः, 7शताब्द्याम् उद्योतकरः, 9शताब्द्यां वाचस्पतिमिश्रस्य 9शताब्द्यामेव वाचस्पतिमिश्रस्य जन्माभूत्। पुनः 84-900तम शतके उदयनाचार्यः भवति। नवीनाः नव्यन्याय शैल्याम् उत नव्यनैयायिकाः सन्ति। 12शताब्द्यां गङ्गेशोपाध्यायः, 50-12शताब्द्यां वर्धमानोपाध्यायः, 50-12शतमे वर्षे पक्षधरमिश्रः, 50-14शतमे वर्षे शङ्करमिश्रः, 25-शतके वासुदेवसार्वभौमः, 47-50-शतके रघुनाथशिरोमणिः, 70-500-1सहस्रतमे वर्षे मधुरानाथतर्कवागीशः, 25-16शतमे वर्षे जगदीशतर्कालङ्कारः, 50-16शतमे वर्षे गदाधरभट्टाचार्यः च आसीत्। एवं प्राचीननव्यनैयायिक उत नव्यन्याय परिचयः जातः इति मन्ये। धन्यवादः।